अथ 17 सर्गः। पुत्रत्वं तु गते विष्णौ राज्ञस्तस्य महात्मनः। उवाच देवताः सर्वाः स्वयंभूर्भगवानिदम् सत्यसन्धस्य वीरस्य सर्वेषां नो हितैषिणः। विष्णोः सहायान् बलिनः सृजध्वं कामरूपिणः। मायाविदश्च शूरांश्च वायुवेगसमाञ्जवे। न यज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् असंहार्यानुपायज्ञान् दिव्यसंहननान्वितान् सर्वास्त्रगुणसम्पन्नान् अमृतप्राशनानिव। अप्सरस्सु च मुख्यासु गन्धर्वीणां तनूषु च यक्षपन्नगकन्यासु वृक्षविद्याधरीषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च सृजध्वं हरिरूपेण पुत्रां स्तुल्यपराक्रमान्। पूर्वमेव मया सृष्टो जाम्बवान् वृक्षपुङ्गवः जृम्भमाणस्य सहसा मम वक्त्रादजायत। ते तथोक्ता भगवता तत्प्रतिश्रुत्य शासनम् जनयामासुरेवं ते पुत्रान् वानररूपिणः। ऋषयश्च महात्मानः सिद्धविद्याधरोरगाः चारणाश्च सुतान् वीरान् ससुजुर्वनचारिणः। वानरेन्द्रं महेन्द्राभमिन्द्रो वालिनमात्मजम् सुग्रीवं जनयामास तपनस्तपतां वरः। बृहस्पतिस्त्वजनयत्तारं नाम महाकपिम् सर्ववानरमुख्यानां बुद्धिमन्तमनुत्तमम्। धनदस्य सुतः श्रीमान् वानरो गन्धमादनः विश्वकर्मा त्वजनयन्नलन्नाम महाकपिम्। पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशप्रभः तेजसा यशसा वीर्यादत्यरिच्यत वीर्यवान्। रूपद्रविणसम्पन्नावश्विनौ रूपसम्मतौ मैन्द्रम् च द्विविधम् चैव जनयामास तु स्वयम्। वरुणो जनयामास सुषेणम् नाम वानरम् शरभम् जनयामास पर्जन्यस्तु महाबलः। मारुतस्यौरसः श्रीमान् हनूमान् नाम वानरः वज्रसंहननोपेतो वैनतेयसमोजवे। सर्ववानरमुख्येषु बुद्धिमान् बलवानपि ते सृष्टा बहुसाहस्रा दशग्रीववधोद्यताः। अप्रमेयबला वीरा विक्रान्ताः कामरूपिणः ते गजाचलसङ्काशा वपुष्मन्तो महाबलाः। ऋक्षवानरगोपुच्छाः क्षिप्रमेवाभिजज्ञिरे यस्य देवस्य यद्रूपम् वेषो यश्च पराक्रमः। अजायत समन्तेन तस्य पृथक् पृथक् गोलाङ्गूलेषु चोत्पन्नाः किञ्चिदुन्नतविक्रमाः। ऋक्षीषु च तथा जाता वानराः किन्नरीषु च देवा महर्षि गन्धर्वास्ताक्ष्य यक्षा यशस्विनः। नागाः किम्पुरुषाश्चैव सिद्धविद्याधरोरगाः बहवो जनयामासुर्हृष्टास्तत्र सहस्रशः। चारणाश्च सुतान् वीरान् ससृजुर्वनचारिणः वानरान् सुमहाकायान् सर्वान् वैवनचारिणः। अप्सरस्सु च मुख्यासु तथा विद्याधरीषु च नागकन्यासु च तदा गन्धर्वीणां तनूषु च कामरूपबलोपेता यथा कामविचारिणः। सिंहशार्दूलसदृशा दर्पेण च बलेन च शिलाप्रहरणाः सर्वे पर्वतयोधिनः। नखदंष्ट्रायुधाः सर्वे सर्वास्त्रकोविदाः विचालयेयुः शैलेन्द्रान् भेदयेयुस्थिरान् द्रुमान् क्षोभयेयुश्च वेगेन समुद्रम् सरिताम् पतिम्। दारयेयुः क्षितिम् पद्भ्यामाप्लवेयुर्महार्णवान् नभस्थलम् विषेयुश्च गृह्णीयुरपि तोयदान्। गृह्णीयुरपि मातङ्गान् मत्तान् प्रव्रजतो वने नर्दमानांश्च नादेन पातयेयुर्विहङ्गमान्। ईदृशाणाम् प्रसूतानि हरीणाम् कामरूपिणाम् शतसहस्राणि यूथपानाम् महात्मनाम्। ते प्रधानेषु यूथेषु हरीणाम् हरियूथपाः बभूवुर्यूथपः श्रेष्ठान् वीरांश्चाजनयन् हरीन्।
अन्ये रक्षवतः प्रस्थानुपतस्थुः सहस्रशः अन्ये नानाविधान् शैलान् काननानि च भेजिरे सूर्यपुत्रम् च सुग्रीवम् शक्रपुत्रम् च वालिनम् भ्रातरावुपतस्थुस्ते सर्वे च हरियूथपाः नलम् नीलम् हनूमन्तमन्यांश्च हरियूथपान् ते तार्क्ष्यबलसम्पन्नाः सर्वे युद्धविशारदाः विचरन्तोर्दयन् सर्वान् सिंहव्याघ्रमहोरगान् महाबलो महाबाहुर्वाली विपुलविक्रमः जुगोपभुजवीर्येण ऋक्षगोपुच्छवानरान् तैरियम् पृथिवीशूरैः सपर्वतवनार्णवा कीर्णा विविधसंस्थानैर्नानाव्यञ्जनलक्षणैः तैर्मेघवृन्दाचलकूटसन्निभैर्महाबलैर्वानरयूथपाधिपैः बभूवभूर्भीमशरीररूपैः समावृता रामसहायहेतोः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 17 सर्गः।